ओम नमः पाणिनिकात्यायन पतंजलि शब्द विद्या संप्रदाय कर्तृभ्यो नमो महद्भ्यो गुरुभ्यो वंशर्षिभ्यो नमो मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धांत कौमुदीयं विरच्यते तत्र परिभाषा प्रकरणम् इदानीम् अस्माकं प्रचलत् वर्तते। तत्र अस्माभिः एतावता यानि सूत्राणि अधीतानि तत्र सर्वत्रापि अस्माभिः एतत् प्रतिपादितमेव। किम् इत्युक्ते नाम अनियमे नियमकारिणी परिभाषा इति परिभाषा सूत्राणां नियमकारत्वम् अस्माभिः तत्र सर्वत्रापि व्यवस्थापितं। यः तावत् यस्तनपाठे सूत्रद्वयम् अस्माभिः अधीतं तस्मिन् इति निर्दिष्टे पूर्वस्य तस्मात् सूत्रस्य इति च तत्र तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यत्र किमुक्तं सप्तमी निर्देशेन विधीयमानं कार्यं यद्भवति तत् वर्णान्तरस्य अव्यवहितस्य पूर्वस्य भवति इत्युक्तमासीत्। अनन्तरम् एवमेव तत्र तस्मात् इत्युत्तरस्य इत्यत्रापि तथैव प्रतिपादितं। किम् इत्युक्ते पञ्चमनिर्देशेन क्रियमाणं कार्यं यद्भवति तद् वर्णान्तरेण अव्यवहितस्य परस्य बोध्यम्। पूर्वस्य इत्युक्ते सप्तमीनिर्देशः वर्तते चेत् वर्णान्तरेण अव्यवहितस्य पूर्वस्य भवति, पञ्चमनिर्देशः अस्ति चेत् वर्णान्तरेण अव्यवहितस्य परस्य भवति। तत्र उदाहरणानि च उक्तानि अस्माभिः, तत् सर्वम् अवगतम्। इदानीं ततः अन्यदेकं सूत्रं वर्तते अलोन्त्यस्य इति। अलः अन्त्यस्य इति वर्तते। अलः इति षष्ठी वर्तते, अन्त्यस्य इति वर्तते एव। तत् उभयोः विशेषणविशेष्य भावः। अन्त्यस्य अलः, अलः विधिः भवति। एवं कस्य अलः इत्युक्ते अन्त्यस्य अलः इति। तर्हि अन्त्यस्य इति विशेषणम्, अलः इति विशेष्यं। तर्हि अलः विधिः भवति, अन्त्यस्य विधिः, अन्त्यस्य अलः इति अर्थः आगच्छति। एवमुक्ते तत्र अर्थस्तु पूर्णतया नावगम्यते। किं नाम इत्युक्ते पूर्वसूत्रात् अत्र षष्ठस्थाने योगादि सूत्रमस्ति किल, तस्मात् सूत्रात् षष्ठी इति तत्र अनुवर्तते। अनन्तरं स्थाने इत्यपि षष्ठीस्थाने योगा इति सूत्रात् षष्ठी इत्यपि स्थाने इत्यपि अनुवर्तते। तर्हि षष्ठी इति यद्वर्तते मम मुखं न दृश्यते दृश्यते इति विकल्पः भवद्भिः लिख्यते लक्ष्मणमहोदय। भवन्तः मुखं न दृश्यते दृश्यते इति न दृश्यते दृश्यते इति नवेति भाषावत् नाम दृश्यते चेत् दृश्यते, न दृश्यते इति नाम कदाचित् डिस्प्ले भवति, कदाचित् न भवति इति वा। एकवारं भवन्तः भवतां नेट्वर्क् पश्यन्तु, कदाचित् नाम एवं स्यात्, ओहो कदाचित् दृश्यते कदाचित् न दृश्यते। ओके, विभाषायाः उदाहरणं विकल्पः इति। एकवारं दृश्यते एकवारं न दृश्यते इति चिन्ता नास्ति, इदानीं भविष्यति। तत्र किमस्ति इत्युक्ते षष्ठीस्थाने योगा इत्यतः षष्ठी इति स्थाने इति च अनुवर्तते। तर्हि षष्ठी अनन्तरं निर्दिष्टे इत्यपि अनुवर्तते। तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यस्ति खलु, ततः निर्दिष्टे इत्यपि अनुवर्तते। षष्ट्यन्ततया तस्य विपरिणामः भवति। तर्हि षष्ठी निर्दिष्टस्य तावत् स्थाने नाम षष्ठी नाम यः अल् षष्ठ्या निर्दिष्टः तस्य षष्ठी निर्दिष्टस्य स्थाने अन्त्यस्य अलः आदेशः भवति। नाम यत्र षष्ठ्या निर्देशः वर्तते अन्त्यस्य अलः स्थाने आदेशः भवति इति पर्यवसानं भवति। एवञ्च स्थाने विधीयमानः यः आदेशः, स्थाने कश्चित् भवति तस्य स्थाने भवति खलु, तर्हि स्थाने विधीयमानः आदेशः षष्ठीनिर्दिष्टः वर्तते चेत् तदानीं यतोहि किमर्थं तथा उच्यते अनेकाल् इत्यादिषु तत्रापि षष्ठीनिर्देशः भवति, तथापि तत्र अनेकाल् इति अस्ति इति हेतोः सर्वस्य सः आदेशः भवति सम्पूर्णस्य स्थाने। अतः यत्र तु षष्ठीनिर्देशः वर्तते तर्हि स्थाने विधीयमानः यः आदेशः भवति सः अन्त्यस्य अलः स्थाने भवति इत्युच्यते। एवञ्च अनया रीत्या तत्र अर्थः उक्तः।
उदाहरणम् एकं पश्यामः, यथा त्यदादीनामः इति बहुधा अस्माभिः अन्यत्र अन्यत्र तस्य उपयोगः कृतः। उदाहरणस्य प्रकृते स्वीकृत्य कथयामः। किमित्युक्ते सर्वं म्यूट् कुर्वन्तु, मध्ये पुनः तत्र मया पुनः पुनः म्यूट् कर्तव्यं भवति भवतः, स्वयं कुर्वन्तु। यथा त्यदादीनामः इति वर्तते, त्यदादीनाम् अह इति आदेशः भवति इति किल। तर्हि त्यदादीनां विधीयमानः यः आदेशः सः अन्त्यस्य भवति। यत्, त्यद्, तद् इत्यादि शब्दाः सन्ति तत्र। तत्र कथम् इत्युक्ते त्यदादीनाम् अह भवति। तर्हि त्यदादीनाम् अह भवति इत्युक्ते त्यदादीनाम् इति या षष्ठी श्रूयते, षष्ठ्याः श्रवणात् तत्र अन्त्यस्य अलः स्थाने तत्र भवति इति अनेन सूत्रेण नियमः क्रियते। एवं तर्हि तथा सति किं आयाति नाम त्यद्, तद्, यद् इत्यादि ये शब्दाः सन्ति नाम तत्र तत्र त्यदादिषु ये पठिताः तेषु अन्त्यस्य स्थाने भवति। तर्हि तद्, त्यद्, यद् इत्यादिषु दकारः अन्त्ये आयदा एवं वर्णः अस्ति। तत्र वर्णः इति कथं लब्धम् इत्युक्ते तत्र वीडियो अपि कृपया तत्र म्यूट् कुर्वन्तु। वीडियो नाम तदपि इन्विसिबल् कुर्वन्तु, यतोहि तत्र क्लेशः भवति मध्ये। एवञ्च वर्णः इति कथम् आगतम् इत्युक्ते अल् इत्युक्ते वर्णपर्यायः। अल् नाम वर्णपर्यायः। कथं वर्णपर्यायः? अयुन् इत्यारभ्य नाम अकारादारभ्य प्रथमतः हल्, शशसर् हल् इति अन्तिमपर्यन्तं ये वर्णाः इत्युक्ते सर्वेपि वर्णाः आयाताः। तर्हि सर्वे वर्णाः आयाताः इति हेतोः अल् नाम वर्णपर्यायः। यः कश्चन एकः वर्णः भवति, तर्हि यः अन्त्यः भवति तस्य स्थाने इति। सः अन्त्यः अल् यः कोऽपि वा भवतु, तस्य स्थाने आदेशः भवति षष्ठी यदि निर्दिष्टा। नाम षष्ट्या यदि निर्देशः वर्तते चेत् षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः स्थाने आदेशः भवति। तेन त्यद्, तद् इत्यादिषु, त्यदादीनामः इत्यादिषु अन्त्यस्य भवति। एवमेव दिव औत् इति अन्यदेकं सूत्रम् अस्माभिः दृष्टं। दिव ओत्, दिव उत् इत्यादिकं। तत्रापि किं भवति? दिवः औकारान्तादेशः भवति सुविभक्तौ। एवं द्यौः इति रूपं यदा साध्यते तत्रापि दिव् औ इति अस्ति। एवं तत्र गुणवृद्धिप्रसङ्गे अस्माभिः तस्य सूत्रस्य उदाहरणत्वेन स्वीकारः कृतः आसीत्। इदानीम् अत्र षष्ठीविषये तत्र किम् उक्तमासीत्? अन्तादेशः भवति। यदि गुणवृद्धिशब्दाभ्यां गुणवृद्धिः विधीयते इति तत्र रीत्या नोच्यते, तर्हि गुणवृद्धिशब्दम् उच्चार्य तत्र औकारः विहितश्चेत् इकः स्थाने स्यात्, तत्र इक्पदस्य उपस्थितिर्भवति इति तस्मिन् प्रसङ्गे प्रत्युदाहरणत्वेन अस्माभिः स्वीकृतमासीत्। इदानीम् अत्र प्रकृते दिवः औत् इति, दिवः इति षष्ठी श्रूयते इति कारणात् अन्त्यस्य अलः इत्युक्ते वकारस्य स्थाने औकारः भवति। एवमेव दिवौत् इति अस्ति, तत्रापि उकारः वकारस्य स्थाने भवति, षष्ठी श्रूयते इति हेतोः इति अनेकत्र तत्र उदाहरणानि सन्ति। एवमस्ति। अनया रीत्या षष्ठीनिर्दिष्टस्य अन्त्यस्य नाम अन्त्यस्य अलः आदेशः भवति इति एतावता आयाति। आदेश इति किमर्थं वक्तव्यं? षष्ठीनिर्दिष्टस्य अन्त्यस्य भवति इत्युक्ते अलः आदेशः स्यात् इति खलु तत्र वृत्तौ उक्तं। तर्हि आदेशः स्यात् इत्युक्ते अनेन किं वार्यते नाम यत्र तावत् इदानीं टित्, कित्, मित् इत्यादिकं यत्र किञ्चित् चिह्नम् उच्यते, लिङ्गं किञ्चित् उच्यते, ते सर्वेपि आगमाः भवन्ति, टित्, कित्, मित् इत्यादयः। एवं तथा सति किं भवेत्? कदाचित् आर्धधातुकस्य इड् वलादे, आर्धधातुकस्य इड् भवति वलादेः, नाम वलादि आर्धधातुकस्य इड् भवति। तर्हि आर्धधातुकस्य तत्र किमस्ति? तत्रापि किमपि नोक्तम्, आगमः वा किमपि। आर्धधातुकस्य नाम वलादेः आर्धधातुकस्य इट् भवति इत्युक्तं किल। तथा सति तत्रापि आर्धधातुकस्य इति षष्ठीनिर्देशः वर्तते। तर्हि तत्रापि अन्त्यस्य भवति इत्युक्ते आर्धधातुकप्रत्यये इदानीं तृच् प्रत्ययः वर्तते इति मन्यताम्।
तर्हि ऋकारात् प्राक् इत्त्वेन तथा भवेत् इति तथा न, नाम ऋकारात् प्राक् भवति इति न वक्तव्यं, स तु आगमः एवम्। अतः अत्र स्थाने इति अनुवर्तते किल, षष्ठीस्थाने योगः, अतः स्थाने भवति इति। षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः भवति इत्युक्ते अलः इत्यपि अत्र षष्ठी श्रूयते। तर्हि षष्ठीस्थाने योग इत्यत्र अनिर्धारितसम्बन्धविशेषः षष्ठीस्थाने योगः बोध्यः इति सोऽपि वाक्यार्थः, नाम सोऽपि अर्थः अत्र आनीय तेन किं भवति, षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः अत्र षष्ठी वर्तते, तर्हि अलः आदेशत्वेन, नाम अलः अन्त्यस्य स्थाने आदेशत्वेन जायते, यस्य विधानं भवति तत् इति। अनया रीत्या संपूर्ण स्पष्टतया वाक्यार्थः संगच्छति। यदि आदेशः इति नोच्यते तर्हि आर्धधातुकस्य ड्वलादेः इत्यत्र क्लेशः स्यात्। किञ्च अलः इति अन्त्यस्य अलः आदेशः भवति इति किल। सामान्यतया यदि अन्त्यस्य इति मात्रं सूत्रं भवेत् कदाचित्, अन्त्यस्य नाम अलः इति नोच्यते सूत्रे, तर्हि अलः इति षष्ठी किल, अन्त्यस्य इति उच्यताम्, नाम यत्र षष्ठी श्रूयते षष्ठी इति अनुवर्तते, तर्हि षष्ठी निर्दिष्टस्य अन्त्यस्य भवति, एवं वा। तर्हि अलः इति नोच्यते चेत् तदानीं कः क्लेशः। अस्माभिः किम् उक्तम्, अलः इति विशेष्यम्, अन्त्यस्य इति विशेषणम्, अन्त्यस्य अलः स्थाने भवति इति किल। तर्हि यदि केवलं तत्र अन्त्यस्य इति मात्रम् उच्यते तर्हि यत्र पदाधिकारः वर्तते पदस्य इति, यत्र कुत्रचित् अङ्गाधिकारः अस्ति, तर्हि तत्र सर्वत्र किं स्यात्, अङ्गस्य कृत्स्नस्य स्थाने, सम्पूर्णस्य अङ्गस्य स्थाने अथवा सम्पूर्णस्य पदस्य स्थाने सः आदेशः प्रसज्येत। यथा संयोगान्तस्य लोपः इति उच्यते, संयोगान्तं यत् पदं तस्य लोपः स्यात् इति, तदन्तस्य इति तु फलितार्थकथनं किल। अतः संयोगान्तं यत् पदं तदन्तस्य लोपः स्यात् इत्युक्ते तत्तु फलितार्थतया उच्यते, परन्तु संयोगान्तस्य पदस्य लोपः स्यात् इति खलु अर्थः तत्र उच्यते मुख्यतया। तर्हि संयोगान्तस्य पदस्य लोपः भवति, तर्हि पदस्य सम्पूर्णस्य स्यात्, परन्तु संयोगान्तं यत् पदं संयोगान्तस्य लोपः, तर्हि संयोगान्तस्य इति षष्ठी श्रूयते। अतः तत्र अलः इति कथनेन किं भवति, संयोगान्तस्य पदस्य यः अन्त्यः अल् भवति तस्य लोपः भवति इति, एवम्। अतः तत्र पदस्य इति अधिकारे सम्पूर्णपदस्य न स्यात् इति। किञ्च अन्यत्रापि पदस्य इति अधिकृत्य वसुस्त्रंसु स्वंसु अनडुहां द इति अनडुह इति शब्दे इदानीं दकारः विधीयते खलु अन्त्यादेशः अन्त्यस्य, तर्हि अनडुह इत्यत्र परमानडुह इति शब्दादपि विधीयमानः यः दः इति भवति सः सम्पूर्णस्य पदस्य प्रसज्येत। कुतः, पदस्य यदि अधिकारः वर्तते, तस्मात् कारणात् वसुस्त्रंसु द्वंसु अनडुहां दः इत्यत्रापि नाम सान्तो वस्वन्तस्य संसादेश्च दः स्यात् पदान्ते इति यदा तत्र उक्तं, तर्हि पदान्ते भवति इति पदान्तस्य इति पदस्य इति अधिकृतं, तर्हि सम्पूर्णस्य स्थाने स्यात् इति एतादृशरीत्या क्लेशः भवति इति तद्वारणे अलः इत्यपि तत्र सूत्रे वक्तव्यम्, एवं। नाम तत्र प्रत्येकमपि पदस्य सार्थक्यमस्ति। अतः अलः इति उच्यते चेत् षष्ठीनिर्दिष्टस्य यः आदेशः भवति, एवं। तर्हि सः किं सूत्रम् इत्युक्ते, तत्र सूत्रसङ्ख्यां लिखामि, तत्र भवन्तः 8-72 अष्टाध्यायी सूत्रसङ्ख्या वर्तते 8-72 चतुस्रंसु चतुस्रंसु इत्यादिना चतुस्रंसु ध्वंसु इदं सूत्रमस्ति, अत्र मया लिखितमस्ति, एतत् सूत्रं भवन्तः पश्यन्तु। अतः इदानीं किं जातं, षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः स्यात् इत्यत्र अस्माभिः एकैकमपि दृष्टम्। आदेशः इति नोच्यते चेत् प्रदर्शयिष्यामि। इदं लिखितं किल, तत्र हलन्तशब्दाधिकारे तत् सूत्रम् आगच्छति, हलन्तपुल्लिङ्गप्रकरणे वर्तते तत्।
अस्य सूत्रस्य अर्थापेक्षा नास्ति। इदानीं केवलम् उदाहरणार्थं प्रदर्श्यते, पीपीटी द्वारा यदा उच्यते तदानीं सर्वं कथयामि। तर्हि अलोन्त्यस्य इत्यनेन अस्माभिः ज्ञातमेव किं तत्र षष्ठे स्थाने योग इत्यतः षष्ठी स्थाने इति अनुवर्तते, निर्दिष्टे इति च तस्मिन् निर्दिष्टे पूर्वस्य इत्यतः अनुवर्तते। तर्हि षष्ठी निर्दिष्टस्य तस्य निर्दिष्टे इत्यस्य षष्ट्यन्ततया विपरिणामः क्रियते। तर्हि षष्ठी निर्दिष्टस्य नाम षष्ठ्याः निर्देशः वर्तते, तत्र तस्य तत्र तावत् अन्त्यः अल् भवति, तस्य स्थाने आदेशः भवति यः कोऽपि यः विधीयमानः भवति इत्यर्थः तत्र आसीत्। एवं सति तत्र किं जातं, त्यदादीनामः इति उदाहरणम् अस्माभिः प्रदर्शितं, यत् तत् इति। इदानीं पश्यन्तु। अत्र पश्यन्तु, त्यदादीनामः त्यदादीनामः इत्यत्र सूत्रमिदं किल, त्यदादीनाम् अः इति वर्तते। तर्हि यः इति रूपमस्ति, यत् शब्दः वर्तते। तर्हि यद् इत्यत्र दकारः अन्त्यः भवति। तर्हि त्यदादीनाम् अः भवति इत्युक्ते सम्पूर्णस्य भवति वा, त्यद् तत् यद् इत्यादीनां नैव। तत्र त्यदादीनां यः अन्त्यः, अलोन्त्यस्य इति परिभाषा तत्र स्वीय उपस्थित्या एवम् अर्थं बोधयति, त्यदादीनाम् अः भवति कस्य, अन्त्यस्य अलः स्थाने भवति। तर्हि अन्त्यस्य अलः स्थाने इत्युक्ते अत्र यदादिषु पठितः यद् इति शब्दः, यद् इति प्रातिपदिकं, तत्र यदिति यत् प्रातिपदिकमस्ति तस्य अन्त्यः अल् भवति, दकारः, अस्य दकारस्य स्थाने अकारः भविष्यति। एवम् अनया रीत्या अत्र वर्तते। अन्यदुदाहरणमस्ति दिव औत् इति। दिव इत्यस्य सुविभक्तिपरे औकारादेशः वक्तव्यः। एवं तर्हि अयम् औकारादेशः कस्य भवेत् इति चेत्, अयम् औकारः वकारस्य स्थाने भवति, अन्त्यस्य अलः। दिवः उच्यमानः सौपरे औकारादेशः अन्त्यस्य वकारस्य स्थाने भवति इति। दिव उत् इत्यत्रापि एवमेव स्वीक्रियताम्। दिवः इति भवति, तत्र सन्धिवशात् दिव औत् इति श्रूयते। एवं दिव औत् इति सूत्रमस्ति। तत्र दिव् इत्यस्य इत्यस्मात् सुक्रियते, सु इत्यनन्तरं वकारस्य अन्त्यस्य अलः औकारः भवति इति एतादृशरीत्या वर्तते। अनन्तरम् अन्यदेकम् उक्तमासीत्, आदेश इति किम्। तत्र आदेशः इति पदं नास्ति चेत् सूत्रे, आदेशः इति पदं किमर्थम् इति प्रश्ने किं समाहितं तत्र षष्ठी इत्युक्ते, इदानीं आर्धधातुकस्य नाम पृथक् पृथक् लिखामि। सूत्रं तु एवमस्ति, आर्धधातुकस्य ड्वलादेः, आर्धधातुकस्य ड्वलादेः इति सूत्रमस्ति। पदच्छेदः क्रियते चेत् वलादेः अर्थः भवति वलादेः आर्धधातुकस्य इट् भवति, इट् इति आगमः भवति। तर्हि आर्धधातुकस्य इति षष्ठी अत्र श्रूयते किल, इट् तु आगमः भवति। तर्हि इदानीं यदि आदेशः इति नोच्यते, तर्हि अयमपि यः आगमः भवति सोऽपि अन्त्यस्य भवति इत्युक्ते, इदानीं तृच् इति वर्तते किल, तृच् प्रत्ययः भवति, धातोः परत्वेन उच्यते। धातोः परत्वेन तृच् इत्युक्ते किं स्यात्, पित्वात् आद्यवयवः भवति किल। तर्हि तृच् इत्यत्र वर्णद्वयमस्ति। तृ नाम धातुः, कश्चन धातुः भवति, कोऽपि धातुः भवति। एवं कोऽपि धातुः वर्तते, तथा तृच् प्रत्ययः वर्तते। तृच् इति प्रकारः इत्संज्ञकः। तर्हि तृच् इत्यत्र कथमस्ति स्थितिः, तृ अनन्तरं ऋकारः। तर्हि आर्धधातुकस्य इति उच्यमानः, नाम आदेशः इति नोच्यते चेत् षष्ठी अत्रापि निर्दिष्टा किल आगमविषये। तर्हि अत्रापि किं भवेत्, आर्धधातुकस्य वलादेः आर्धधातुकस्य, वलादिः आर्धधातुकप्रत्ययः भवति तृच् प्रत्ययः। तर्हि वलादेः आर्धधातुकस्य तृच् प्रत्ययस्य
इट् भवति इत्युक्ते अन्त्यस्य भवति। तर्हि अत्र तुच् इत्यत्र तुकारः तु इति अनन्तरं ऋकारः वर्तते। तर्हि अयम् इट् इति टित्वा तस्माभिः किम् उक्तम् आद्यवयवः भवति तर्हि अन्त्यस्य भवति। तर्हि अन्त्यः भवति ऋकारः। तर्हि ऋकारस्य भवति इत्युक्ते अयं तु आगमः किल। तर्हि ऋकारम् अपनीय तस्य स्थाने भवति इति नास्ति। ऋकारस्य आद्यवयवत्वेन भवति चेत् अत्र मध्ये जायते टूर् इति। नाम ऋकारात् प्राग् अत्र इदं स्यात्। अपेक्षते तु कुत्र धातोः परं नाम अयं यः प्रत्ययः अस्ति अस्य आद्यवयत्वेन अत्र इड् अपेक्षते। अवगतं? यः कोऽपि धातुः अस्ति ततः परं तत्र इड् अपेक्षते इति स्थितिर्वर्तते। कोऽपि धातुः ततः त्रच् प्रत्ययः वेदा आर्धातुकप्रत्ययः तस्य आर्धधातुकप्रत्ययस्य विधीयमानः इट् अन्त्यस्य इति उच्यते चेत् ऋकारात् प्राक् आद्यवयत्वेन अत्र भवति टकारात् परं ऋकारात् पूर्वं भवति टु इति। वस्तुतः अपेक्षते कुत्र अयं टकारः कुत्र अपेक्षते नाम इट् इति सोरि इकारः इत् इति नाम अत्र आद्यवयवः भवति खलु इ इति भवेत् अत्र अपेक्षते। अवगतं किल। अतः आदेशः इत्युच्यते। तर्हि आदेशः इत्युच्यते चेत् षष्ठी नाम अलोन्त्यस्य इति सूत्रं कुत्र प्रवर्तिम् अर्हति केवलम् आदेश विषये। अत्र तावत् आर्धधातुकस्य इट् आगमः भवति अयम् आदेशः नास्ति किल। इति कारणात् अत्र तावत् आदेशः किं नाम आदेशपदेन किम् उच्यते। तर्हि अत्र किं जातं प्रकृते यत्र तावत् आगमः भवति इडादि आगमः सः आगमः उच्यमानः यद्यपि अत्र षष्ठी एव निर्दिष्टा वर्तते आर्धधातुकस्य इति एतत् तथापि आदेश इति उक्तम् इति हेतोः अत्र तस्य सूत्रस्य प्रवृत्तिः नास्ति। अतः यस्य यथा उक्तं नाम टित्कितौ यस्योक्तौ तत् आद्यन्तावयवस्था इत्यादिरीत्या तत्र यथा अर्थः वर्णितः तद्रीत्या तस्य प्रवृत्तिः भवति। आदेशविषये एव एतस्य सूत्रस्य प्रवृत्तिः वर्तते। एतद्विषये नास्ति नाम आगमविषये नास्ति। अनन्तरम् इदानीं तत्र उच्यते अलः इति किम्। अलः इति किमर्थं वक्तव्यं सूत्रे अलः इति किमर्थम् इति प्रश्नः कृतः। केवलम् अन्त्यस्य इति सूत्रं भवतु इति। अन्त्यस्य इति सूत्रं वर्तते पूर्वसूत्रात् षष्ठी इति अनुवर्तते। अनन्तरं स्थाने इत्यपि अनुवर्तते। एवम् अनन्तरं निर्दिष्ट इत्यपि अनुवर्तम्। एवं सति अन्त्यस्य इति मात्रं सूत्रमस्ति अनुवृत्तिः भवति षष्ठी स्थाने निर्दिष्टे इति। तर्हि अन्त्यस्य नाम षष्ठी निर्दिष्टस्य स्थाने नाम अन्त्यस्य स्थाने भवति एवं किल। परन्तु अन्त्यस्य स्थाने भवति इत्युक्ते तत्र अयं क्लेशः वर्तते यत्र तावत् इको एणचि इत्यादिषु क्लेशः न परन्तु यत्र तावत् यत्र पदस्य अङ्गस्य वा अधिकारः भवति पदस्य वा अङ्गस्य वा अधिकारः भवति तत्र किं स्यात् अन्त्यस्य विशेष्यत्वेन अन्वयात् नाम तत्र पदस्य अङ्गस्य वा एतदपि षष्ट्यन्तमेव किल पदस्य अत्रापि षष्ठी श्रूयते अङ्गस्य षष्ठी श्रूयते। तर्हि पदस्य अङ्गस्य इत्यादिरीत्या षष्ठी उच्यते चेत् नाम तत्र परस्परम् अन्वयः पदस्य लोपः भवति किल। तर्हि अलः इति नोक्तं। तर्हि अलः नाम अन्त्यस्य अलः एव भवति इति नोच्यते चेत् पदस्य अङ्गस्य वा इत्युक्ते तत्र विशेष्यत्वेन अन्वयात् किं भवति षष्ठी निर्दिष्टस्य इदानीं यत् संयोगान्तस्य लोपः इति अस्ति मन्यते सूत्रं संयोगान्तस्य लोपः। तर्हि संयोगान्तं यत् पदं तदन्तस्य लोपः स्यादिति यथा अर्थः वर्णितः सः अर्थः न स्यात्। किं भवति संयोगान्तस्य पदस्य लोपः भवति संयोगान्तस्य पदस्य लोपः स्यात् इति एवम् अर्थः भवति। तर्हि संयोगान्तं यत् पदं तदन्तस्य सम्पूर्णस्य लोपः भवति इति।
अतः अलः इति उच्यते चेत् अलः इति कथनेन तु किं भवति संयोगान्तं यत् पदं तदन्तस्य अन्त्यस्य लोपः स्यात् अन्त्यस्य अलः लोपः स्यात् इत्युच्यते पदम् अतः अलः इत्यपि वक्तव्यम् इदानीं सर्वं दृष्टं किल तत्र रङ्गप्रियं स्वामीजी पृच्छन्ति किमर्थं ऋकारात् प्राक् किमर्थम् इत्युक्ते अन्त्यस्य भवति इत्युक्तं किल अन्त्यस्य आदेशः भवति नाम अन्त्यस्य आदेशः इति पक्षः नास्ति इदानीम् आदेशः इति न स्वीक्रियते अन्त्यस्य भवति षष्ठीनिर्दिष्टे नाम षष्ठीनिर्दिष्टस्य अन्त्यस्य भवति विधानं तत्र आगमो वा भवतु आदेशो वा भवतु यत्किञ्चित् तर्हि किं भवति तत्र आगमः खलु तर्हि आगमः अस्ति चेत् आद्यवयत्वेन भवति इति तु अस्माभिः पूर्वं निरूपितमेव आद्यन्तोटगिरो तर्हि ऋकारात् प्राक् भविष्यति ऋकारस्य स्थाने इति अर्थस्तु नास्ति ऋकारात् प्राक् भविष्यति इति किल अतः तत्र आदेशः इति वक्तव्यं तेन किं भवति आगमविषये अस्य सूत्रस्य प्रवृत्तिर्नास्ति इति तर्हि अयं विषयः किं भोः किं तत्र किं प्रश्नः कः प्रश्नः संयोगान्तः नाम अरे भोः संयोगः अन्ते त्रचित्यत्र चकारस्य इत्संज्ञा भवति त्रचित्यत्र चकारः अन्त्यः न भवति चकारस्य तु इत्संज्ञा पूर्वमेव विधीयते खलु चकारः चित्स्वरार्थः भवति तृच् प्रत्यये तृ इत्येव अवशिष्यते अनन्तरं संयोगान्तो नाम संयोगो अन्ते यस्य तत् पदं संयोगान्तं पदं यत्र पदान्ते संयोगः दृश्यते हल् द्वयस्य अथवा बहूनां हलां नाम त्रयाणां वा हलां तत्र संयोगः दृश्यते चेत् तत् तादृशं पदं संयोगान्तं पदं भवति इति वर्तते अनन्तरं नित्य इति नित्य इत्यत्र इदं सूत्रं यत् वर्तते नित्य इति अयमपि अन्त्यस्यैव स्यात् इति उच्यते तत्र अलोन्त्यस्य इति अनुवर्तते अलोन्त्यस्य इति सम्पूर्णं सूत्रम् अनुवर्तते एतत् 1153 भवति तद् 1152 भवति अलोन्त्यस्य इत्यनेन यदुक्तं तत्सर्वम् अस्यापि भवति नित्य इत्यस्य नित् इत्युक्ते ङकारः इत्यस्य यथा अनङ् इति आदेशः भवति अनङ् इति आदेशः तातङ् इति तादृशरीत्या तर्हि नित्यः भवति ङकार कख गघङ इति ङकारः यः इत् भवति यदि कस्यचित् तर्हि स च जायमानः निदादेशः यः वर्तते सोऽपि अन्त्यस्यैव भवति इति अयमपि अन्त्यस्यैव स्यात् एव कारणेन किम् उच्यते इत्युक्ते वस्तुतः ये ये निदादेशाः भवन्ति ते निदादेशाः सर्वेपि प्रायः तत्र सर्वेपि निदादेशाः अनेकाल् भवन्ति अनेकाल आदेशाः भवन्ति तर्हि अग्रे सूत्रम् आगमिष्यति अनेकाल्चित् सर्वस्य तर्हि तेन सूत्रेण इदानीम् अनङ् इति आदेशः भवति अङ्गस्य तर्हि अनङ् इति आदेशः यः उच्यते सः अनङ् आदेशः अनेकाल वर्तते तत्र एकाल इत्युक्ते एकस्य असौवल् एवं किल परन्तु एकः नास्ति तत्र अकारः नकारः पुनः अकारः ङकारः इति अनया रीत्या चत्वारः अल्वर्णाः सन्ति अकारः उच्चारणार्थे इत्युच्यते चेदपि त्रयः अल्वर्णाः तत्र सन्ति अनङ् इत्यत्र अन् इत्येव अवशिष्यते तर्हि अनेकालादेशः अस्ति इति हेतोः अनेकाल्चित् सर्वस्य इति सूत्रेण अनङ्गादेशः यः भवति सः सर्वस्यापि स्थाने स्यात् कृत्स्नस्य स्थाने सम्पूर्णस्य स्थाने स्यात् इति तस्मात् तत्र नियमयति नित्य इति सूत्रम् अयमपि नाम निदादेशोऽपि अन्त्यस्य अलः स्थाने एव भवति इति पूर्वसूत्रं सम्पूर्णम् अनुवृत्तम् अतः अनङ् नाम निदितीयः आदेशः षष्ठ्या निर्दिष्टः सः अन्त्यस्य अलः स्थाने भवति इति अनया रीत्या अत्र अर्थः वर्ण्यते एवञ्च
उदाहरणं किम् इत्युक्ते अग्रे कथयति सर्वस्य इत्यस्य अपवादः इति किल। सर्व उदाहरणेन साकमेव पश्यामः, तत्र किञ्चित् इतोपि तत्र वक्तव्यं भवति। अपवादः सर्वस्य इत्यस्य अपवादः इति, सर्वस्य इत्यस्य अपवादः इति उक्तं। सर्वस्य नाम अनेकाल्चित् सर्वस्य इति तस्य एकदेशस्य ग्रहणं कृतं। तर्हि एकदेशस्य ग्रहणं कृतम् इत्युक्ते अनेकाल् इत्यस्य अपवादः इति वा वक्तव्यमासीत्, एवं किल। परन्तु तथा नोक्तं, सर्वस्य इत्यस्य अपवादः नाम सर्वादेशस्य अपवादः भवति इति वा अर्थः वर्ण्यताम्, अथवा सूत्रस्य अपवादः। वस्तुतः तेन सूत्रेण खलु सर्वादेशः, अतः एकदेशस्य ग्रहणं। यथा तत्र पूर्वपदलोप उत्तरपदलोपो द्रष्टव्य इत्यादि रीत्या एकदेशस्य नामग्रहणे एकदेशस्य ग्रहणं क्रियते। किं सत्यभामा भामा इति, सत्यभामा इत्यपेक्षया भामा इत्यपि उच्यते, देवदत्त इत्यत्र देव इत्यपि उच्यते, दत्त इत्यपि। पूर्वपदलोपो वा उत्तरपदलोपो वा तद्रीत्या अनेकाल्शित् भवति सर्वस्य इति, तर्हि सर्वस्य इति तत्र प्रयुक्तम् इत्यपि वक्तुं शक्यते। नो चेत् सुलभतया वक्तव्यं चेत् सर्वस्य यः आदेशः प्राप्नोति अनेकाल्शित् सर्वस्य इत्यनेन तस्य अयम् अपवादः भवति ङित् इति। तर्हि अन्त्यादेशः भवति, अन्त्यस्य अयम् आदेशः भवति, न तु सर्वस्य आदेशः भवति इति। एवं तर्हि को नाम अपवादः इति आदौ उदाहरणं पश्यन्तु। अनङ्सौ इति वर्तते। सख्युरङ्गस्य अनङ् स्यात् सौ परे सुविभक्ति यदा भवति तर्हि सखी इति शब्दः यः वर्तते, सखी इति शब्दस्य नाम सखी इत्यस्य अङ्गस्य अनङ् भवति इति तत्र उक्तं। सखी इति अङ्गस्य सौ परे नाम सु इति विभक्तौ परे अनङ्गादेशः भवति। तर्हि अनङ् इति आदेशः भवति चेत् कथयामि, अनङ्सौ इति सूत्रम्, अनङ् आदेशविधायकं सूत्रं भवति। तर्हि अनङ् इत्यत्र ङकारः इत् भवति, नकारात् अकारः उच्चारणार्थः, एवं। तर्हि अन् इति अवशिष्यते। सखी शब्दः वर्तते, अङ्गम् इत्युक्ते यस्मात् प्रत्ययविधिस्तदादि प्रत्ययङ्गम् इति, नाम यस्मात् प्रत्ययः विधीयते तस्मिन् प्रत्ययपरे पूर्वं यदस्ति तदादि शब्दस्वरूपं यदस्ति तस्य अङ्गसंज्ञा इति उच्यते। तर्हि सख्युरङ्गस्य इत्यस्ति किल, तर्हि सख्युरङ्गस्य अनङ् स्यात्। सख्युरङ्गस्य अनङ् स्यात् इत्युक्ते सखी इति शब्दस्य यदङ्गं नाम सु इति विभक्ति वर्तते खलु, विभक्तिः वर्तते, तस्यां विभक्तौ परतः पूर्वं यद् वर्तते सखी इति तस्य अङ्गसंज्ञा वर्तते। तस्य अङ्गस्य इति मया उक्तं किल, किमर्थं तत्र अलः इति वक्तव्यम्, अन्त्यस्य अलः इति, अन्यथा अत्र किं स्यात्, सम्पूर्णस्य आदेशः स्यात् तद्रीत्या उच्यते। तर्हि अयं निदादेशः यः भवति तर्हि अङ्गस्य सम्पूर्णस्य स्थाने स्यात् सखी शब्दस्य स्थाने। कुतः सूत्रं किं कथयति, अनेकाल् शित् सर्वस्य अनेकाल् शित् च, नाम यः अनेकाल् भवति शित् च भवति, नाम शिदादेशोऽपि यः भवति सः सम्पूर्णस्य स्थाने भवति। सम्पूर्णस्य स्थाने भवति, सखी शब्दस्य स्थाने एव सखी इति शब्दः यः वर्तते ततः परत्वेन सु इति विभक्ति वर्तते, अतः सखी इत्यस्य अङ्गसंज्ञा। तर्हि सम्पूर्णस्य अङ्गस्य स्थाने अनङ् इति आदेशः स्यात्। परं ङित् यः आदेशः भवति स च ङिदादेशः भवन् कस्य भवति, जायमानः ङिदादेशः अन्त्यस्य एव भवति। तर्हि सखी इत्यत्र अन्त्यः भवति इकारः, अवगतं। सखी इत्यत्र सकार अकार खकार इकार इति वर्तते। तर्हि सखी इत्यत्र इकारस्यैव स्थाने अन्त्यस्य अलः इति उक्तं किल, तर्हि अन्त्यः अल् भवति तत्र इकारः। तर्हि अन्त्यस्य अलः इकारस्य स्थाने अनङ् इति आदेशः भवति। तर्हि सखु अन् सखन् इति भविष्यति। अनन्तरं तत्र नान्तस्य उपदाय दीर्घ इत्यादिकं कृत्वा सखान्स् इति भवति। संयोगान्तलोपादिकं कृत्वा सखा इत्यादिकं तत्र रूपं सिद्ध्यति इति। रूपप्रक्रिया विषये अस्माकम् अवधानं नास्ति, इदानीम् अवधानं कुत्र, अनङ् कुत्र भवति इत्यर्थः, एवं तद्रीत्या वर्तते। इदानीं पश्यन्तु, तत्र प्रदर्शयामि। अनङ्सौ इति, अनङ्सौ इत्यत्र किमुच्यते, सख्युरङ्गस्य अनङ्गादेशः भवति सौ परे। सुविभक्तिः अत्र वर्तते, सखीसु,
अत्र पश्यन्तु सखी सु इति अस्ति तत्र सु इति विभक्ति परत्वेन यदा वर्तते तदानीं सखी इति अङ्गस्य इति किमुक्तं मया अङ्गसंज्ञा नाम यस्मात् प्रत्ययविधिः यस्मात् नाम प्रकृतिभूतात् प्रकृति प्रत्यय इति द्वयं भवति खलु सु इति प्रत्ययः तर्हि ततः पूर्वं प्रकृतिः एवञ्च यस्मात् प्रकृतिभूतात् यः प्रत्ययः विधीयते तस्मिन् प्रत्ययपरे तर्हि सुप्रत्यय विधीयते तस्मिन् सुप्रत्ययपरे तदादिशब्दस्वरूपं नाम सखी इति शब्दस्वरूपं यत् वर्तते तस्य अङ्गसंज्ञा भवति इति कथनेन अत्र अङ्गस्य इति अधिकारे इदम् अस्ति अतः अङ्गस्य सम्पूर्णस्य स्यात् कुतः अनङ् इत्यत्र पश्यन्तु नकारः एकः अल् नकारादकारः उच्चारणार्थ नकारः वर्तते अकारश्च वर्तते तर्हि एकः अल् इति नास्ति तत्र बहवः अल् वर्णाः सन्ति अतः बहवः अलः सन्ति इत्युक्ते अनेकालयम् आदेशः भवति तस्मात् अनङ् इति यः वर्तते सम्पूर्णस्य सखी इत्यस्य स्यात् अतः तद्वारणाय वारणं कथं भवति इत्युक्ते नित्य इत्यनेन कथम् उच्यते सर्वस्य इत्यस्य अपवादः इति तत्रापि चर्चां करिष्यामः तर्हि सख्युरङ्गस्य यः भवति सः अन्त्यस्य भवति नाम सखी इत्यत्र सख् इति अस्ति किल तत्र इकारस्य स्थाने अनङ् भविष्यति इकारस्य स्थाने अनङ् भवति तर्हि अत्र तावत् सखन् सु इति भविष्यति सखा इति रूपं भविष्यति अनन्तरम् अत्र आगच्छन्ति अपवादो नाम कः किमुक्तं सर्वस्य इत्यस्य अपवादः नाम ये अनेकालादेशाः भवन्ति तर्हि अनेकालादेशः एवं वर्तते इति हेतोः अनेकाल्शित् सर्वस्य इति प्राप्नोति प्राप्ते तस्य बाधः अनेन क्रियते तस्य बाधनम् अनेन सूत्रेण क्रियते तर्हि बाधनं कदा इत्युक्ते अपवादे सति तर्हि अपवादो नाम किम् उच्यते इत्युक्ते परिभाषा वर्तते अपवादो नाम क इति येन नाप्राप्ते यो विधिरारभ्यते सः तस्य अपवादः भवति किमत्र येन नाप्राप्ते यो विधिः आरभ्यते येन नाप्राप्ते नाप्राप्ते इत्यत्र पश्यन्तु न अप्राप्ते इति नै द्वयम् अस्ति नकारद्वयं न इति वर्तते अनन्तरम् अकारः इतोपि एकः वर्तते तर्हि नै द्वयं यदा उच्यते तर्हि नै द्वये किं करोति नै द्वयं किं करोति अवश्यप्राप्तिं प्रदर्शयति एवं यदा यत्र कुत्रापि नै द्वयस्य प्रयोगः क्रियते नै द्वयस्य यत्र प्रयोगः तत्र नै द्वयं किं करोति नै द्वयं प्रकृतार्थं दृढयति द्वौ नयौ प्रकृतार्थं दृढयतः इति कश्चन नियमः वर्तते यथा नकारद्वयं नै घटितद्वयं नाम निषेधद्वयम् उच्यते चेत् कुत्रचित् एकस्मिन् वाक्ये निषेधद्वयम् उच्यते चेत् प्रकृतार्थं दृढयति नाम अवश्यम् इदमेव इति यथा भवता इदं कार्यं न कर्तव्यम् इति न भवता इदं कार्यं न कर्तव्यम् इति न इत्युक्ते अवश्यमेव कर्तव्यम् इत्यर्थः इदानीं कुत्रापि किम् उच्यते सामान्यतया यदि विधिः क्रियते किं भवता इदं कार्यं कर्तव्यं सामान्यतः उक्तं परन्तु भवता इदं कार्यं न कर्तव्यम् इति न इति पुनः नै तर्हि एवं न कार्यं न कर्तव्यम् इति न इत्युक्ते अवश्यमेव इदं कार्यं कर्तव्यम् इति नयद्वयं तावत् प्रकृतार्थं दृढयति इति हेतोः प्रकृतेऽपि पश्यन्तु येन नाप्राप्ते न अप्राप्ते यो विधिः आरभ्यते स तस्यापवादः इति इत्युक्ते येन इत्यत्र कर्तरि तृतीया वर्तते तस्मात् यत्कर्तृक अवश्यप्राप्तौ इति अवश्यप्राप्तिं प्रदर्शयति नैद्वयम् इति मया उक्तं किल नैद्वयम् अवश्यप्राप्तिं प्रदर्शयति इति हेतोः येन न अप्राप्ते इत्युक्ते अवश्यं प्राप्तौ अवगतं वा येन न अप्राप्ते इत्युक्ते अवश्यं प्राप्ते कर्तरि तृतीया अस्ति इति हेतोः यत्कर्तृक अवश्यप्राप्तौ यो विधिः आरभ्यते
सः आरभ्यमाणः विधिः तस्य नाम अवश्यप्राप्तस्य अपवादः भवति वर्तते। तर्हि इदानीं पश्यन्तु प्रकृते आदौ तावत् इको यणचि एवम् अनन्तरं अकस्सवर्णे दीर्घः सिद्धम् उदाहरणं स्वीकुर्मः अकस्सवर्णे दीर्घः इति एतद्द्वयमस्ति तत्र यत्कर्तृक अवश्य प्राप्तो इत्युक्ते इदानीं श्रीश इत्यादि स्थलेषु अस्माभिः दृष्टमासीत् किल तत्रैव चर्चा कृता श्री ईशः अत्र पश्यन्तु इको यणचि इत्यनेन किम् उच्यते इकः स्थाने यण् स्यात् अचि संहितायां तर्हि अच् वर्तते इक् अत्र वर्तते तर्हि यत्कर्तृक अवश्य प्राप्तो अत्र अवश्यं प्राप्नोति एव इको यणचि तर्हि इको यणचि अत्र पश्यन्तु समन्वयं येन न प्राप्ते इत्युक्ते यत्कर्तृक अवश्य प्राप्तौ तद्रीत्या इको यणचि इति अवश्य प्राप्तौ यो विधिरारभ्यते अकस्सवर्ण दीर्घ इति विधिः आरभ्यते सः आरभ्यमाणः विधिः इत्युक्ते अकस्सवर्णे दीर्घ इति विधिः तस्य नाम अवश्य प्राप्तस्य इको यणचि इत्यस्य अपवादः भवति तर्हि श्रीश इत्यत्र अकस्सवर्णे दीर्घ इत्येव प्रवर्तते एवमेव आद्गुणः इति अस्ति किल आद्गुणः वृद्धिरेचि आद्गुणः वृद्धिरेचि इत्यत्रापि द्रष्टुं शक्यते इत्युक्ते अवर्णादचि परे अत्र किमुच्यते अवर्णात् अवर्णात् अचि परे इत्युक्तम् अत्रापि आद् इति अनुवर्तते अतः आद् नाम अवर्णात् अत्रापि अवर्णात् अवर्णात् अचि परे गुणः भवति पूर्वपरयोः एकादेशः अत्रापि अवर्णात् नाम आद् इति अनुवर्तते अत्र सूत्रे आद् इत्युक्ते पञ्चमी अवर्णस्य तर्हि अवर्णात् एचि परे तर्हि पश्यन्तु अत्र इति वर्तते अवर्णः वर्तते ततः परत्वेन एज्वर्णः एज्वर्णः इत्युक्ते आदौ तावदेवं लिखामि अच् इत्युक्ते अ इ ऋ ऋ ए ओ ए ओ ऐ औ अचि इत्युक्ते अचेतत् सर्वं जातम् अत्रैव एचि परे इत्युक्ते एतावत्पर्यन्तम् एवं गृह्यताम् एच् इत्युक्ते ए ओ ऐ औ एवं किल तर्हि एतत् अच् अपि भवति एतत् सम्पूर्णम् अत्र तावत् इदमपि अस्ति एच् वर्णोऽपि वर्तते तर्हि अवर्णात् अवर्णः कश्चन वर्तते तर्हि अवर्णात् अचि परे कः विधिः आद्गुणः इति वर्तते अनन्तरं वृद्धिरेचि इत्यत्र किं कथयति अवर्णात् एचि परे तर्हि यत्कर्तृक अवश्य प्राप्तौ इत्युक्ते इदानीम् एज् विषये अत्र पश्यन्तु एज् इत्यपि अत्रैव अस्ति किल अच् इत्येव अन्तर्भवति एज् इत्यपि तर्हि यत्र तावत् वृद्धिरेचि इत्यस्य प्रसङ्गः वर्तते तर्हि ए ओ ऐ औ एतत् सर्वम् अचि अपि अन्तर्भवति तर्हि अचि अन्तर्भवति इत्युक्ते आद्गुणः अपि प्राप्नोति अतः यत्कर्तृक अवश्य प्राप्तौ नाम आद्गुणः इति अवश्य प्राप्तौ यो विधिरारभ्यते वृद्धिरेचि इति विधिः आरभ्यते सः वृद्धिरेचि आरभ्यमाणः विधिः अवश्य प्राप्त नाम आद्गुण इत्यस्य अपवादः भवति तर्हि एतादृशस्थलेषु नाम यत्र एज्वर्णः लभ्यते तत्र आद्गुणः न भवति वृद्धिरेचि इति भविष्यति इति एतद् उदाहरणम् इदानीम् एतद् उदाहरणद्वयं प्रदर्शितम् एवं ततः अत्र आगच्छन्तु प्रकृते अनेकाल्चित् सर्वस्य अनेकाल्चित् सर्वस्य इति वर्तते अनन्तरम् अनेकाल्चित् सर्वस्य अनन्तरं निच्च एवं इति वर्तते तर्हि अनेकालपि अस्ति निदपि अस्ति तर्हि अत्र किं भवति यः आदेशः अनेकाल् यः आदेशः अनेकाल् भवति
सः सर्वस्य भवति। सः सर्वस्य भवति। एवमेव ङिच् इत्यत्र अनङ् इत्यादिकमस्य उदाहरणं किल ङिदादेशः। यः यः ङिदादेशः सर्वोऽपि अनेकालेव अस्ति, सर्वोऽपि अनेकाल् भवति। अनङ् यथा अनङ् इत्यादि यथा अनङ् एवम् उदाहरणं प्रदर्शितं। तर्हि इदानीं किं जातम् अनङ् अवङ् इत्यादिकं सर्वं तर्हि प्रकृते स्वविषये अवश्यं प्राप्तं नाम यत्कर्तृक अवश्य प्राप्तौ अनेकाल्सित् सर्वस्य यदि अवश्य प्राप्तौ यो विधिरारब्धः नाम अयम् अनेकाल् अस्ति इति हेतोः अवश्यं प्राप्नोति एव। एवञ्च स्वविषये अवश्यं प्राप्तौ नाम यत्कर्तृक अवश्य प्राप्तौ नाम अनेकाल्सित् सर्वस्य इति अवश्य प्राप्तौ यो विधिः ङिच्च इति आरब्धः सः तस्य नाम सः आरभ्यमानः ङिच्च इति विधिः अनेक अवश्य प्राप्तस्य नाम अनेकाल्सित् सर्वस्य अपवादः भवति इति। तर्हि इदानीं मया उदाहरणं प्रदर्शितं खलु अनंसौ इति सखीसु इत्यादिषु। तर्हि तत्र किं भवति सखी इत्यत्र सुप्रत्यय परे परतः अनङ्गादेशः प्राप्नोति सः वस्तुतः सम्पूर्णस्य प्राप्नोति परन्तु ङिच्च इति अपवादः वर्तते इति हेतोः ङिदादेशः खलु ङकारस्य संज्ञा वर्तते अत्र अतः ङित्वात् अन्त्यस्य भवति इत्युक्ते अन्त्यः अत्र इकारः वर्तते तर्हि इकारस्य एव भवति तर्हि सखन् इति भविष्यति। अनया रीत्या अयं विषयः अत्र दृष्टं किल सर्वम्। अनन्तरम् अन्यदपि अस्ति किमित्युक्ते ङिच्च इति यदि शास्त्रं यद्वर्तते ङिच्च इति शास्त्रं यदि वर्तते अनेकाल् विशेषेषु ङित्सु यदि न प्रवर्तते तर्हि तदनर्थकमेव स्यात् इति एवम्। अतः किं जायते इत्युक्ते ङिच्च इति शास्त्रं निरवकाशमपि भवति यतोहि तत्र एकम् अवधेयं यत्कर्तृक अवश्यप्राप्तौ यो विधिरारभ्यते सः तस्य बाधकः एकं तु विशेषविहितत्वेन बाधकत्वं निरवकाशत्वं बीजम् इति। तर्हि यदि इको यणचि नाम अकस्सवर्णे दीर्घः यत्र प्राप्नोति तत्र इको यणचि अवश्यं प्राप्नोति एव। अनेकाल् इत्युक्ते न एकः अनेकः अनेकः अल् यस्य सः अनेकाल् इति यस्मिन् आदेशे अनेक अल् वर्णाः सन्ति। इदानीम् अनङ् इति आदेशः तत्र चत्वारः अल् वर्णाः श्रूयन्ते खलु अकार नकार अकारं नकार इति अनेकाल आदेशः भवति। अनेकाल इत्युक्ते अनेके अल् यस्मिन् इति वा उच्यताम् अथवा एकः अल् यस्य इति एकाल न एकाल अनेकाल यथा कथञ्चित् समासः क्रियतां नो प्रॉब्लम। इदानीं किम् उच्यमानम् आसीत् इत्युक्ते निरवकाशत्वं तत्र बीजं भवति। कथं निरवकाशत्वं नाम अपवादः कथं वक्तव्यम् इत्युक्ते इदानीं सवर्णे दीर्घ इत्यत्र अवश्यं प्राप्तिः वर्तते कस्य इको यणचि इत्यस्य। यदि सर्वत्रापि इको यणचि इत्येव स्यात् अकस्सवर्णे दीर्घः कुत्र प्रवर्तनीयः कुत्रापि तस्य प्रवृत्तिः न स्यात् तर्हि निरवकाशं तत् सूत्रमेव व्यर्थं भवेत्। अतः निरवकाशत्वं बीजम् अपवाद बाधके अपवादरूपेण। एवमेव द्वितीयम् उदाहरणम् आसीत् आद्गुणः वृद्धिः एचि इति। तर्हि अवर्णात् अचि परे अवर्णात् एचि परे इति तर्हि अवर्णात् एचि परे अचि इति तत्र उक्तम् इति तत् शास्त्रमपि आद्गुण इत्यपि प्राप्नोति वृद्धिरेचि यत्र प्रवर्तते तत्र प्राप्ते यत्कर्तृक अवश्य प्राप्ते यो विधिरारब्धः यदि सर्वत्रापि आद्गुण इत्येव स्यात् तर्हि कुत्रापि वृद्धिरेचि इति सूत्रस्य फलमस्ति वा न स्यात् तस्य प्रवृत्तिरेव न स्यात् अतः तद् व्यर्थं भवति। तस्मात् एतादृशस्थलेषु किं जायते निरवकाशत्वमपि बीजं भवति विशेषविहितत्वात् इदं शास्त्रं प्रबलम् अस्ति इति हेतोः अनेकाल्सित् सर्वस्य अस्य बाधकं भवति। अनेकाल्सित् सर्वस्य इति सूत्रस्य इदं ङिच्च इति सूत्रं बाधकं भवति इति। तर्हि एतावता अस्माभिः अलोन्त्यस्य अनन्तरं
अनेकाल सॉरी नित्य इति एतद्द्वयं यदस्ति सूत्रद्वयं द्वयोः सूत्रयोः विषये अद्य पठितम् इदानीं संक्षेपेण सर्वं सारं सर्वं कथयामि यतो हि अग्रिमसूत्रमारभ्यते चेत् पुनः न समाप्यते निमेषत्रयमेव वर्तते अतः 5 निमेषेषु सर्वम् अद्यतनपाठस्य सारं कथयिष्यामि प्रश्नान्तरं तु नास्ति खलु रङ्गप्रियन् स्वामी अनेकाल नाम कः इति अनेकाल इति अवगतं किल रङ्गप्रियन् स्वामीजी अनेकाल इति मया उक्तं श्रूयते वा इदानीं किं वर्तते सारः मया उच्यते सूत्रद्वयस्य यद्यत् प्रतिपादितं प्रथमं सूत्रमध्ये अस्माभिः दृष्टम् अलोन्त्यस्य इति अलः अन्त्यस्य अन्त्यस्य इति विशेषणं भवति अन्त्यस्य अलः विधिः भवति एवं किल अन्त्यस्य अलः विधिः भवति कः विधिः इत्युक्ते षष्टिस्थाने योगा इति सूत्रान्त षष्टि इति अनुवर्तते स्थाने इत्यपि अनुवर्तते अनन्तरं निर्दिष्टे इति तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यस्मात् अनुवर्तते तर्हि सर्वं यदा समुदितं भवति समुदितस्य वाक्यार्थः कथं सम्पद्यते इत्युक्ते षष्ठी निर्दिष्टस्य निर्दिष्टे इति यदस्ति नाम षष्ट्यन्ततया विपरिणामः क्रियते तर्हि षष्ठी निर्दिष्टस्य स्थाने नाम स्थाने इति तु अलः इत्यत्र अन्वेति अलः इत्यत्र षष्ठी श्रूयते खलु अन्त्यस्य अलः इति अतः षष्ठी निर्दिष्टस्य अन्त्यस्य अलः स्थाने भवति किम् आदेशः एवं तर्हि अन्त्यस्य अलः स्थाने आदेशः भवति इत्युच्यते आगमविषये इदं नोक्तं तस्य फलमपि प्रदर्शितम् एवं च षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः स्थाने भवति इत्युक्ते तत् अपनीय भवति खलु तर्हि निवर्त्यनिवर्तकभावः तत्र आयाति तस्मात् आदेशविषये एव इदं सूत्रं प्रवर्तते यदि अत्र सूत्रे तस्य उदाहरणं सूचितं मया किं तत्र दिव औत् इति दिवः अन्तादेशः स्यात् इति तत्र अर्थः वर्ण्यते कथम् अन्तादेशः स्यात् इत्युक्ते दिवः इत्यत्र षष्ठी वर्तते तत्र षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः आदेशः भवति इत्युक्ते विभक्तौ परतः सौ इति विभक्तौ परतः वकारस्य अयम् औकारः भविष्यति द्यौः इति रूपं तत्र सिद्ध्यति एवमेव दिव उत् इति वर्तते तदेकम् उदाहरणमासीत् अनन्तरं त्यदादीनामः इति प्रथम उदाहरणम् अस्माभिः उक्तम् आसीत् एवम् अतः कानिचन उदाहरणानि अस्माभिः तत्र दृष्टानि एवं कानिचन उदाहरणानि इत्युक्ते तत्र त्यदादीनामः दिवौत् दिवौत् इत्यादिरीत्या तत्र सर्वम् उक्तम् अन्त्यस्य अलः त्यदादीनाम् इत्यत्रापि किं भवति त्यदादीनाम् इति या षष्ठी श्रूयते षष्ठी श्रवणात् षष्ठी निर्दिष्टस्य अन्त्यस्य नाम त्यद् तद् यत् इति ये तत्र पठिताः गणे शब्दाः तेषाम् अन्त्यस्य नाम दकारस्य स्थाने तत्र आदेशः भवति अकारः इति एवं तर्हि तत्र प्रश्नः आसीत् आदेशः इति किमर्थं वक्तव्यं षष्ठीनिर्दिष्टस्य अन्त्यस्य विधिः भवति इति उच्यतां यत्र षष्ठीनिर्देशः वर्तते तर्हि षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः विधिः भवति इत्युक्ते षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः विधिः भवति इत्युक्ते सः विधिः आगमो वा आदेशो वा यत्किञ्चित् वा आदेशः इति किमर्थं वक्तव्यम् इत्युक्ते यदि तथा उच्येत नाम आदेशः इति न कथ्यते तर्हि किं स्यात् तृजादिषु नाम तृच् प्रत्ययः वर्तते आर्धधातुकस्येड् वलादेः तत्रापि षष्ठी श्रूयते आर्धधातुकस्य वलादेः इति तर्हि वलादेः आर्धधातुकस्य यः इट् प्रत्ययः नाम इट् आगमः यः विधीयते सः इडागमः आगमः अस्ति खलु तर्हि आद्यवयत्वेन भवति तर्हि कुत्र स्यात् अन्त्यस्य स्यात् इत्युक्ते तृच् इति यः प्रत्ययः तत्र तृ इत्यत्र ऋकारः चकारस्तु इद् भवति इत्संज्ञकः तर्हि तृ इत्यत्र ऋकारात् प्राग् इकारः भविष्यति अपेक्षते तु कुत्र प्रत्ययात् प्राग् बलादि आर्धधातुकप्रत्ययः भवति तथा पूर्वं स्यात् अतः आदेशः इत्युच्यते चेत् तत्र वारणं भवति कुतः अयं तु न आदेशः
अयं तु आगमः भवति तर्हि आगमविषयसूत्रस्य प्रवृत्तिर्नास्ति इति आदेशग्रहणं कृतं स्थाने इति पद आचर्यात्। अनन्तरम् अलः इति किमर्थम् अन्त्यस्य अलः भवति इत्युक्ते कुत्रचित् नाम इदानीं पदस्य इति अधिकारः अङ्गस्य इति अधिकारः वर्तते तर्हि किं स्यात् सम्पूर्णस्य अङ्गस्य पदस्य नाम यदा विशेष्यत्वेन तस्य अन्वयः क्रियते तर्हि षष्ठीनिर्दिष्टस्य पदस्य भवति आदेशः अङ्गस्य भवति आदेशः तर्हि सम्पूर्णस्य स्थाने कदाचित् आदेशः स्यात् यदा संयोगान्तस्य लोपः संयोगान्तस्य षष्ठी श्रूयते तर्हि संयोगान्तं यत्पदं तस्य लोपः स्यात् तर्हि किं स्यात् संयोगान्तं यत्पदं तस्य लोपः इति सम्पूर्णं पदस्य लोपः प्रसज्येत अतः अन्त्यस्य इति उक्तं किल तर्हि अन्त्यस्य अलः इत्युच्यते चेत् तत्र संयोगान्तं यत् पदं तदन्तस्य अन्त्यस्य अलः नाम अन्त्यस्य अलः अयं लोपरूप आदेशः भवति तर्हि अन्त्यवर्णस्य एव लोपः तत्र भविष्यति पदस्य लोपः न भवति इति एतत् निरूपितं ततः एतादृशरीत्या तस्य सूत्रस्य अर्थं वर्णयित्वा नित्य इति सूत्रं वर्तते ततः परम् अत्र अलोन्त्यस्य इति अनुवर्तते सम्पूर्णं सूत्रं तर्हि तत्र यथा अर्थः आसीत् षष्ठीनिर्दिष्टसन्त्यस्य तद्रीत्या अत्र अलः अन्त्यस्य इति नित्य इति उच्यते तर्हि नित्य तत्र तु षष्ठीनिर्दिष्टस्य नित्य इति यदस्ति नाम ङिद् इत्युक्ते ङकारः इत्यस्य तर्हि ङिदादेशः यः भवति सः ङिनादेशः भवन् अन्त्यस्य भवति इत्येव अन्त्यस्य अलः एव ङिदादेशोऽपि भवति एवं तर्हि अन्त्यस्य अलः एव ङिदादेशोऽपि भवति इति कथनम् उच्यते नित्य अयमपि अन्त्यस्यैव स्यात् एवकारः तत्र एव इत्युक्ते किं व्यावर्त्यते एवकार इदमेव कर्तव्यम् इत्युक्ते अन्यत् न कर्तव्यम् इति व्यावृत्तिः क्रियते खलु तद्वत् अन्त्यस्य नाम नित्य इति यदस्ति तद् अयमपि अन्त्यस्यैव स्यात् इत्युक्ते किं व्यावर्त्यते इत्युक्ते अनेकाचित् सर्वस्य इति सूत्रे ये तावत् ङिदादेशाः वर्तन्ते ते सर्वेपि अनेकालादेशाः भवन्ति अतः अनेकालादेशाः सन्ति इति हेतोः सर्वस्य स्थाने स्यात् सम्पूर्णस्य पदस्य अङ्गस्य वा यस्य उक्तं तस्य स्यात् इति हेतोः तस्य व्यावृत्तिः क्रियते एवकारेण अतः ङिदादेशः यः भवति सोऽपि अन्त्यस्य अलः स्थाने एव भवति यथा अनङ् इति अनङ्सौ इत्यादिषु अवङ् इति वर्तते अनङ् इति वर्तते एतत् सर्वम् अन्त्यस्यैव भवति इति उक्तम् यथा तत्र सख्युरङ्गस्य सौ परे अनङ् इति आदेशः वक्तव्यः तर्हि कस्य भवति सखी इति सम्पूर्णस्य अङ्गस्य भवति वा नैव अङ्गस्य इत्युक्ते यस्मात् प्रत्ययविधिस्तदादि प्रत्ययङ्गं यस्मात् प्रकृतिभूतात् नाम सखी इत्यस्मात् प्रकृतिभूतात् यः सु इति प्रत्ययः कृतः तस्मिन् सुप्रत्यये परे सखी इति तदादिशब्दस्वरूपं यदस्ति सखी इति स्वरूपं तत् अङ्गसंज्ञं भवति इति कारणात् तत्र सम्पूर्णस्य अङ्गस्य प्राप्नोति तर्हि उच्यते अन्त्यस्य अलः एव भवति इति अनेकाल्शिः सर्वस्य इत्यनेन सम्पूर्णस्य स्यात् अतः कुतः अनेकाल्त्वात् परन्तु ङिदस्ति इति हेतोः अयं यः ङिदादेशः सः अन्त्यस्य भवति नाम सखी इत्यत्र इकारः यः वर्तते तस्य भविष्यति इति अनया रीत्या तेन साधितं सर्वस्य इत्यस्य अपवादः इत्युक्तं नाम तत् सूत्रं बाधित्वा तेन तस्य सूत्रस्य व्यावृत्तिः क्रियते इत्युक्ते तेन सूत्रेण यत् प्राप्नोति तस्य व्यावृत्तिः किल सर्वादेशस्य अतः सर्वादेशः न भवति तद् व्यावर्त्य इदं प्रवर्तते इत्युक्ते तद् बाधित्वा तं प्रबाध्य इदं प्रवर्तते इति हेतोः सर्वादेशं प्रबाध्य अथवा सर्वादेशं बाधित्वा इदं प्रवर्तते इत्युक्ते अपवादो नाम कः इति अस्माभिः चर्चितं तत्र अपवादो नाम येन न प्राप्ते यो विधिरारभ्यते स तस्य अपवादः भवति इति अपवादस्य स्वरूपं परिभाषा इति वा लक्षणं वा तर्हि येन न प्राप्ते यो विधिरारभ्यते इत्यत्र येन इति कर्तरि तृतीया तर्हि यत्कर्तृक यत् शब्दः वर्तते तथा तृतीया तर्हि यत्कर्तृक न अप्राप्ते इति तत्र नयद्वयं नयद्वयं यत्र कुत्रापि प्रयुज्यते तर्हि प्रकृतार्थं दृढयति एवं तर्हि प्रकृतार्थं दृढयति इत्युक्ते इदं न कर्तव्यम् इति न इति उच्यते चेत् इदमेव कर्तव्यम् इत्यर्थः अनेन पथा भवता न गन्तव्यम् इति न तर्हि अनेनैव पथा गन्तव्यम् अन्यथा किं भवति सामान्यतया एवं वक्तुं शक्यमासीत् अनेन पथा गन्तव्यम् इति परन्तु अनेन पथा न गन्तव्यम् इति न अनेनैव पथा गन्तव्यम् इत्यर्थः तत्र आयाति नयद्वयं यदा प्रकृतार्थं दृढयति
तर्हि तद्रीत्या येन नाम यत्कर्तृक न अप्राप्ते इत्युक्ते अवश्यं प्राप्ते, तर्हि यत्कर्तृक अवश्य प्राप्तौ यो विधिरारभ्यते सः आरभ्यमाणः विधि अवश्य प्राप्त विधेः, तस्य नाम अवश्य प्राप्त विधेः अवश्य प्राप्तस्य विधेः अपवादः भवति। तत्र अस्माभिः उदाहरणं दृष्टम्, उदाहरणद्वयं तत्र दृष्टान्तं तया दृष्टं, तत्र अस्य समन्वयः अत्रापि कृतः। यदा इको यणचि अकस्सवर्णे दीर्घ, तर्हि यत्र यत्र अकस्सवर्णे दीर्घ प्राप्नोति सर्वत्र इको यणचि इत्यस्य प्राप्तिरस्ति। तर्हि यत्कर्तृक अवश्य प्राप्तौ नाम इको यणचि इति प्राप्तो यह विधि आरभ्यते अकस्सवर्ण दीर्घ इति विधिः आरभ्यते, सः आरभ्यमाणः अकस्सवर्ण इति विधिः तस्य इको यणचि इति सूत्रस्य अवश्य प्राप्त विधेः अपवादः भवति। एवमेव आद्गुणः वृद्धिरेचि इत्यत्र अस्माभिः दृष्टम्। आद्गुणः इत्युक्ते अवर्णादचि परे पूर्वपरयोः गुणः भवति। एवमेव वृद्धिरेचि इत्यत्र किम् उच्यते, अवर्णादेचि परे वृद्धिरेकादेशः भवति पूर्वपरयोः। तर्हि एज् इत्यपि अचि अन्तर्भवति इति हेतोः तदंशे आद्गुणः इति सूत्रं प्राप्नोति। आद्गुणः इति अवश्यं प्राप्तौ, आद्गुणः इति अवश्यं प्राप्तौ विधिः आरब्धः वृद्धिरेचि इति। तर्हि वृद्धिरेचि इति तस्य अपवादः भवति। एवं तत्साजात्येन प्रकृतेः पश्यन्तु किं जातं, यत्कर्तृक नाम अनेकाल्सित् सर्व अनेकाल्त्वात् अनङ्गादेशाः अनङ् इत्यादि आदेशाः सन्ति। निदादेशाः सर्वेपि अनेकालादेशाः भवन्ति इति हेतोः अनेकाल्त्वात् सर्वादेशे प्राप्ते अनेकाल्सित् सर्वस्य इति प्राप्ते यो विधिरारब्धः नाम अवश्यं प्राप्तिः अस्ति तस्य। तर्हि अवश्य प्राप्तौ यो विधिः आरब्धः कः, निच्च इति। तर्हि सः निच्च इति तस्य अपवादः भवति। तस्य आरभ्यमाणः विधिः निच्च, तस्य नाम अवश्य प्राप्त विधेः अपवादः भवति इति अनया रीत्या अस्माभिः समन्वयः कृतः। तस्मात् निच्च इति अनेकाल्सित् सर्वत्वेन प्रवर्तते इति एते अंशाः अस्माभिः अद्य प्रतिपादिताः। तत्र यत्कर्तृक नाम यत्कर्तृक नाम येन इति कर्तरि तृतीया किल, तर्हि यत्कर्तृक इति यः कश्चित् कर्ता भवति तत् कर्तृ नाम येन निषेधः उच्यते अथवा विधिः उच्यते, तर्हि यत्कर्तृक अवश्य प्राप्तो इदमेव एवं कर्तव्यम् इति तद्रीत्या। अस्तु, तर्हि धन्यवादाः सर्वेषां कृते। अद्य पुनः श्वः तावत् यथा समयं मिलामः। एते नाम सूत्रे ये अद्य अस्माभिः उक्ते तयोः विषये भवद्भिः ज्ञातमेव स्यात्। श्वः पुनः यथा समयं